festivals, the heartbeat of our culture, they sparkle in our tradition. They bring people together, light up homes, and fills heart with joy, color, and celebration. And now through vibrant steps and festive beats, our VP dancers are here to bring that magic on the stage. Gear up to feel the beats of India's biggest celebrations, all in one energetic dance. From the joyful drums of Ganesh Chaturthi to the playful charm of Krishna Jayanti and the colorful joy of village festival, the sound of temple bells to the beat of Parai. This is the celebration of heart, heritage and happiness. And Rupa, it's time to welcome our dancers to bring alive the spirit of devotion, the rhythm of village life, and the joy of thousand smiles all on one stage. Here we present our festival fighters. Dear audience, get ready to cheer. The moment is here. Guys, the stage is all yours. A timeless story from our scriptures presented in the ancient and beautiful language Sanskrit. Today our friends are here to enact how great epic Ramayana beautifully reflects these 7 habits of highly effective people. Exactly, the Ramayana is more than an epic. It is a guide for effective living. By following these habits, we can be disciplined students, responsible leaders, and better human beings. Dear audience, be ready to travel back in time and still learn lessons for today. Let your hearts connect with this divine tale and enjoy the magic of classical language and timeless value. Now, presenting Ramayana, a Sanskrit drama filled with devotion and courage. Audience, Jantam Rama Rameti. unless you are seated, you will not be able to enjoy the program. Arukya Kavita I request everyone to be seated and enjoy the program. Kokilam. भो मयूरपक्ष Audience, please be किं seated. गायन् आगच्छसि? आं लेखनी अयं रामायणस्य मङ्गलश्लोकः एव भवान् किं लिखति? अहं सप्तसोपानानि लिखामि। सप्तसोपानानि किमर्थं? भो अस्माकं छात्राः नेतारः परिवर्तयितुं लिखामि। एतानि नवीनानि तीक्ष्णानि च। हे पुरातन किञ्चित् शृणोतु, सक्रिया भव, अन्तं चिन्तयित्वा आरभस्व, प्रधानकार्यं प्रथमं कुरु, उभयोः जयः चिन्तनीयः, प्रथमम् अवगच्छ अनन्तरम् अवगम्य सहकार्यं कुरु, स्वकर्तृत्वं नवीकुरु। हा हा हा, हे लेखनी, यथा त्वया उक्तं तथैव अस्माकं छात्राः रामायणे शब्दसद्गुणः इति नाम नाटकम् अभिनेष्यन्ति। सर्वे आगच्छन्तु, द्रक्ष्यामः। भो मयूरपक्ष, अहमपि आगच्छामि। प्रथमदृश्यं महाराजः दशरथः ऋष्यशृङ्गस्य उपदेशेन पुत्रकामेष्टियागं करोति। महाराज दशरथ, किमर्थं शोकाकुलः असि? आर्य महामुने अभिवादये। किं वदिष्यामि, पुत्रहीनोऽस्मि किल। मास्तु शोकः, पुत्रकामेष्टियागं कुरु, तव पुत्रोत्पत्तिः निश्चयं भविष्यति। साधु महर्षि, भवद्भिः एव अयं यागः कर्तव्यः। तथास्तु। ॐ सुदर्शनाय विद्महे बालचक्राय धीमहि तन्नो चक्र प्रचोदयात्। स्वाहा। भो दशरथ, इदं पायसं तव पत्नीनां ददातु। मङ्गलानि भवन्तु। द्वितीयदृश्यं दशरथः रामाय राज्याभिषेकं निश्चितः। तत् ज्ञात्वा जुगुप्सिता मन्थरा तन्त्रेण रामं वनं प्रेषयति। हे राम, तव कारणेन मम कुटिलरूपं जातं। त्वां प्रतिकर्तुं मे अवसरः प्राप्तः। हे मन्तरे, किं चिन्तयसि? रामस्य अभिषेकः इति वार्ता श्रुता। आम्, एषा शुभा वार्ता। सर्वे आनन्दिनः सन्ति। अहो मूढे,
राज्यं भरताय याच। अस्तु, मम पुत्रः भरतः एव राज्यम् अर्हति, परं तत् कथं सम्भवति? साध्यमेव। पूर्वं दशरथेन वरद्वयं दत्तं किल, तत् प्रष्टुम् इदानीं समयः। महाराजा आगच्छति, मा विस्मर, मा विस्मर। अये कैकेयी का चिन्ता? ओ महाराज, पूर्वं भवता वरद्वयं दत्तं किल? आम्, अनेन किम्? एकेन वरेण राज्यं भरताय दीयताम्, अन्येन रामः 14 वर्षाणि वनं गच्छतु। अये कैकेयी, त्वया याचितं वरद्वयं कथं दास्यामि? अहो ईश्वर! राज्यं भरताय एव, तदेव मम निश्चयः। यथा मया उक्तं तदेव पालय। अये कैकेयी, मम प्रिये! गच्छामि। हे राम, मम प्रियपुत्र 14 वर्षाणि वनं गच्छ इति कथं वदिष्यामि? पितुः वचनं पालनमेव धर्मः। अहं वनं गच्छामि। प्रियजनक, आशीर्वादं कुर्वन्तु। हे राम, मा गच्छ, मम प्रियपुत्र मा गच्छ। हा रामा, रामा, रामा। तृतीयदृश्यं वने रामः सीतया लक्ष्मणेन सह निवसति। तदा रावणः सीताम् अपहरति। प्रभो, तत्र पश्य, अतिसुन्दरः स्वर्णमृगः। तं मृगं वाञ्छामि। हे सीते, तव कृते आनयामि। हे लक्ष्मण, मृगम् अनुसृत्य गतः रामः न प्रत्यागतः। किम् अभवत् इति त्वं गत्वा पश्य। भवत्याः वचनम् अनुसरामि। इमां रेखां मा तरन्तु। हे राम, हे अग्रज, कुत्र अस्ति भवान्? हे दशरथपुत्र, हे राम। भवती भिक्षां देहि, भवती भिक्षां देहि, भवती भिक्षां देहि। कः त्वम्? अहं रामस्य भक्तः, किञ्चित् आहारं ददातु। हा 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 हा। रे दुष्ट, मुञ्च मां, मुञ्च मां। हा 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 हा। अहं राक्षसः रावणः मया सह आगच्छ। हा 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 हा। हे भज भज। दुष्ट, मुञ्च मां, मुञ्च मां। हे राम, परित्रायताम्। चतुर्थदृश्यं वने श्रीरामः सबरीं सुग्रीवम् आञ्जनेयं च मिलति। ॐ रामाय नमः। ॐ रामाय नमः। कदा तव दर्शनं प्राप्नोमि? अये शबरी, अये शबरी। हा, भगवद्दर्शनेन सन्तुष्टाहम्। एतानि फलानि ते धारयामि। गृहाण। अग्रज, मास्तु। एतेषु फलेषु शबर्याः भक्तिः एव दृश्यते। स्वादूनि एव मोक्षप्राप्ता भव। अनुगृहीतोऽस्मि, अनुगृहीतोऽस्मि, अनुगृहीतोऽस्मि। महोदय, वायुपुत्रः सुग्रीवस्य सेवकः आञ्जनेयः
एषः दशरथपुत्रः श्रीरामः अहं लक्ष्मणः सुग्रीवं द्रष्टुम् आगतौ। हे सुग्रीव अस्माकं सहायं कर्तुं राजपुत्रौ आगतौ। हे मित्र मम राज्यं भार्यां च प्रापयितुं सहायं कुरु। अस्तु त्वं वालिं युद्धाय आमन्त्रय। यथा उक्तं तथैव करिष्यामि। पञ्चमदृश्यं वालिसुग्रीवयोः युद्धं प्रचलति। रे वाली, हे वाली, युद्धाय आगच्छ। हे सुग्रीव माम् आमन्त्रयति युद्धाय आगच्छ। हा हा हा। अशोकवने आञ्जनेयः सीतां मिलति रामस्य ऊर्मिकां च प्रदर्शयति। जय श्रीराम। कः रामनामं जपति, कः रामनामं जपति, एतत् रावणस्य माया वा? जय श्रीराम, जय श्रीराम। कः त्वम्? अहं रामदूतः आञ्जनेयः। पश्यन्तु देवी रामस्य अङ्गुलीयकं। रामस्य इदं, रामस्य इदम्। अये जननी किम् अभवत्? किमर्थं रोदनम्? हे आञ्जनेय अहम् अति सन्तुष्टा अस्मि, धन्योऽस्मि, धन्योऽस्मि। हे अम्ब मा शुचः, रामः शीघ्रं त्वां नेष्यति इति उक्त्वा विरमामि। हे वानर, हे वानर। सप्तमदृश्यं रामः समुद्रमार्गेण लङ्कां प्रविशति। रामरावणयोः युद्धस्य आरम्भः। दुष्टः दशाननः मृतः, धर्मः रक्षितः, सीतापि रक्षिता। अष्टमदृश्यं रामस्य राज्याभिषेकः।